जगत शिवेन वचसा त्वादिर्साक्षावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अभ्यवोचत विभक्ता प्रभवो दैव्यो विशत हरिपुष्ट सर्वाश्रयातु भार्यः असौ यस्ताम्रो अरुण उत बभ्रुः मङ्गलः ये देवागुं रुद्रा अभितो दिक्षुस्मिता सहस्रसो वैशागुं प्रेरयीमहे असौ यो वसर्पतिनीलग्रीवो विलोहितः उदैनं गोपाभिषण्णभिषण्मुदभार्यः उदैनं विश्वा भूतानि स विष्णो विडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुसे अथो ये अस्य सत्त्वानो हन्तेभ्योऽपरं नमः प्रमुञ्च धन्वनस्वमुपयोरार्तियोर्जां याश्चते हस्तैषवः पराता भगवो वः अवतप्यधनुस्तवं सहस्राक्षसते सुधे निषेय सल्यानामुखा शिवो नः सुमनाभव विद्यन्नरुग्मपर्दिनो विशल्यो वायवागुं पुरा अने सन्नश्येषवहाभुनस्य निसन्दतिः याते हेतेर्हि दुष्टमस्ते बभूवते धनुः तयास्मादिष्वतस्त्वमयस्मया परिभुजा नमस्ते अस्त्वायुधाय नातताय कृष्णवे उभाभ्यामुदके नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् गृहतु विश्वतः अतो यमिषुभिस्तभारे अस्मन्निवेदितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनायेति शान्तपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यो पशूनां पतये नमो नमः स्वस्तिञ्जनाय कृषेमते पत्नीनां पतये नमो नमो बभ्रुषाय विभ्राभिवेगानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवश्चरेते जगतां पतये नमो नमो रुद्राय तथा विनेक्षेत्राणां पतये नमो नमः सूताय हत्याय वनानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो मन्त्रिदेवारिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्विताय औषधीनां पतये नमो नमः उज्जैर्घोषाय वृन्दयते पत्नीनां पतये नमो नमः कृष्णभीताय भावये सत्त्वनां पतये नमः नमः समानाय विद्याधिनां पतये नमो नमः प्रभुवाय निषङ्गिणे पतये नमो नमो निषङ्गिणेषु शिवते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निषेवते परिचरायारण्यानां पतये नमो नमः शिखाविद्योजिनागुं सद्यो उष्णतां पतये नमो नमो शिवभ्यो नक्तञ्चरभ्यः प्रकृतानां पतये नमो नमः कृष्णेशिरेगिरिचराय कुलुञ्चानां पतये नमो नमः शिशुमभ्यो धन्वादिभ्यश्च भो नमो नमः आतन्वादेभ्यः परिदधानेभ्यश्च भो नमो नमः आयश्चभ्यो विशिषभ्यश्च भो नमो नमो शभ्यो विश्वभ्यश्च भो नमो नमः आशिनेभ्यश्च यानेभ्यश्च भो नमो नमः स्वभ्यो जातभ्यश्च भो नमो नमः कृष्णभ्यो धामभ्यश्च भो नमो नमः सभाभ्यः सभापतिभ्यश्च भो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च भो नमः नमः आध्यादिनीभ्यो विविध्यन्तीभ्यश्च भो नमो नमः उदयाभ्यस्मृंहतीभ्यश्च भो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च भो नमो नमः घ्रातेभ्यो घ्रातपतिभ्यश्च भो नमो नमः गणेभ्यो
पतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महभ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः रथेभ्यश्च रथेभ्यश्च वो नमो नमः रक्षभ्यो रथधारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः कुञ्जश्रेभ्यो निषादेभ्यश्च वो नमो नमः ऋषिभ्यश्च वो नमो नमः मृगयुभ्यश्च निभ्यश्च वो नमो नमः स्वभ्यश्च पतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्माय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः प्रवर्तिने च विरुक्तकेशाय च नमः सहस्राक्षाय च शतधन्वये च नमो गिरिशाय च श्रीकृष्णाय च नमो वीरस्तमाय च सुमते च नमो रस्वाय च वामनाय च नमो विहते च वर्षीयसे च नमो मृद्वाय च संवृत्तने च नमो अग्र्याय च प्रथमाय च नमः आसवे चाधिराय च नमः श्रीप्रियाय च श्रीभ्याय च नमः ऊर्ण्याय च वस्वन्याय च नमः श्रोतस्याय च प्रीत्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः ऊर्ध्वजाय च परजाय च नमो मध्यमाय च पगर्भाय च नमो जघन्याय च बुद्धियाय च नमः शोभ्याय च प्रतिसर्गाय च नमो याव्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः शोभ्याय च वसाम्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चासुरताय च नमः शूराय च वविन्दते च नमो वर्मिने च वरुदिने च नमो निर्मिने च कवचिने च नमः शूराय च श्रुतसेनाय च नमो दुर्गुभ्याय च हरण्याय च नमो ऋषभे च प्रमिषाय च नमो भूताय च परिषाय च नमो निषङ्गिने च सुधिमते च नमः रेष्मे सभे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः भाट्याय च नीत्याय च नमः शोध्याय च सरस्याय च नमो नाट्याय च वैशन्ताय च नमः गोप्याय च भट्याय च नमो वर्षाय च वर्षाय च नमो वेद्याय च विद्युत्याय च नमः वेद्याय च भक्त्याय च नमो वाक्याय च रेस्मियाय च नमो वासव्याय च वासुवाय च ओम हर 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 ओम नमः सोमाय च रुद्राय च नमः आम्राय च रुद्राय च नमः संगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्ते च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः स्थानाय नमः सम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवकराय च नमः वेद्याय च पूर्याय च नमः आर्याय च भार्याय च नमः प्रकरणाय गोकरणाय च नमः आधार्याय च लाभ्याय च नमः षष्ठ्याय च प्रेम्याय च नमः त्रिकट्याय च प्रभाव्याय च नमोलिङ्गाय च प्रभद्राय च नमः श्रीपुंशिवाय च क्षयणाय च नमः प्रपर्दिने च पुलस्तये च नमो गोष्ठ्याय च दिव्याय च नमः कव्याय च दिव्याय च नमः भाट्याय च नभ्येष्ठाय च नमो प्रलयाय च निवेष्टाय च नमः पागुंसभ्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो गोप्याय गोलभ्याय च नमः ऊर्ध्याय च सूर्याय च नमः वर्णाय च वर्णसभ्याय च नमो पौर्णमाणाय च विघ्नते च नमः आकृते च प्रकृते च नमो भक्तिभ्यो देवानां हृदयेभ्यो नमो विचिरकेभ्यो नमो विचिन्वतेभ्यो नमः आनिहतेभ्यो नमः आनिहतेभ्यः लाभे अङ्गसत्स्वते दरिद्रन्नीललोहिता येषां पुरुषाणां येषां पशूनां माघे माधो मोहेषां किञ्चनामाय लाभे
शिवा धनु शिवा विश्वाहवेशि शिवा रुद्रस्य वेशसि मया नो विरजीवसे इमागुं रुद्राय तव सेव परिणेते स्वयंक्रीडाय प्रवरामहे मतिं यथा न समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् ननातुरम् विरातो रुद्रोतनो मयस्कृति स्वयंक्रीडाय नमसा विधेमते यत्सञ्चयोश्च मनुराय चेतिता ततश्याम तव रुद्रं प्रणीतौ मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानो क्षितम् मानो अधीर्पितरं मोदमातरं क्रियामानस्तनुवो रुद्रवीरिषः मानस्तोटे तनुवे मानायिषुमानो गोषुमानो अस्येषु वीरिषः वीरामानो रुद्रमाहितो वदेह विष्मन्तो नमसा विधेमते आराते भोम्न उदपुरुषस्ये जयप्रियाय सुनमस्ते अस्तु रक्षा च नो अधिकदेव भूतराजः सर्वरक्षद्विवर्धाः सुरेशुरन्दर्पसदैयुवानं विहन्तमुपान्मुक्तम् विराजरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव मन्युसेनाः परिणो रुद्रस्य भेते पृणत्तु परिप्रेषस्य दुर्गतिर्वायोः अवस्थिरा भगवत्यस्तनुस्वमेधस्त्रोणाय तनयाय मृडय मेधुष्टमशिवतमशिवो न सुमना भव परमे वृक्ष आयुधर्विधाय कृत्तिं दशान आचर पिनाकं विभ्रदागहि विवेकविरोहित नमस्ते अस्तु भगवः यास्ते सहस्रकुम्भेतयो नमस्मन्निव पन्तुताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः दासामीशानो भवतः पराश्रं महसाशिः सहस्राणि सहस्रतो ये रुद्रादिभूम्याः एषाकुं सहस्रयोजने भगन्वानि कल्पसि अस्मिन् महत्यर्घवेदे परीक्षे भवानि नीलग्रीवाणि कल्पाः सदा अदमक्षमाचरा नीलग्रीवाणि कल्पादिवतुं दुर्गा उपस्थिताः ये वृक्षेषु तस्मिन्नयामि लक्ष्मीर्भाविलोहिताः ये भूतानामधिपतयो विशिखासप्तपर्दिनः ते अन्येषु विलीयन्ति पापेषु पिबतो जनान् ये वदामभिरक्षय ऐकभिलायभ्युतः ये तीर्थानि प्रचरन्ति शिखावन्तो निशङ्किनः य एतावन्तश्च भूयागुंसश्च दिशो विप्रापितस्ति तेषागुं सहस्रयोजने वदन्वानि कल्पसि नमो रुद्रेभ्यो ये विविध्यान्ये परीक्षे ये विलीयसामन् पातो वर्षि समस्तेभ्यो दश प्राचेदश दक्षिणादश प्रदेशेदशो देशेदशोर्वासेभ्यो नमस्ते नो नृणयन्तु तेयं कृष्णो यश्च मोद्वयस्थितं भोजं ते ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सुरवोषधेषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु वेदे सहस्रमयुतं पाशा मृत्यो मर्त्यायमन्तवे तान् यज्ञस्य मायया सर्वा नवयजामहे विद्यभे स्वाहा विद्यभे स्वाहा प्राणानां गम्यसि रुद्रो माविशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि तमुष्टुमियस्तुतिस्तुधन्वायो विश्वस्य क्षयति जगस्य यक्ष्वाहा महेशौ मनसाय रुद्रं नमो देवमसुबन्धुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववे सदोयगुं शिवाभिमर्शनः ॐ सौमरसश्च मे भद्रं च मे श्रेयश्च मे भद्रश्च मे यशश्च मे धनश्च मे द्रविणं च मे भरता च मे भर्ता च मे क्षेमश्च मे कृतिश्च मे विश्वं च मे नमश्च मे संवित् च मे ज्ञातं च मे सोश्च मे रसोश्च मे श्रेयं च मे भयश्च मरुतं च मे अमृतं च मे जन्मं च मे कामयश्च मे लीलाश्च मे दीर्घायुत्वं च मे समित्रं च मे भयं च मे सुरं च मे शयनं च मे भूता च मे सुदिनं च मे ॐ
शिवलिंगाय नमः हिरण्याय नमः हिरण्यलिंगाय नमः सुवर्णाय नमः सुवर्णलिंगाय नमः विद्याय नमः विद्यलिंगाय नमः भवाय नमः भवलिंगाय नमः सर्वाय नमः सर्वलिंगाय नमः शिवाय नमः शिवलिंगाय नमः वराय नमः जललिंगाय नमः आत्माय नमः आत्मलिंगाय नमः परमाय नमः परमलिंगाय नमः एतत् सोमस्य सूर्यस्य सर्वलिंगस्य स्थापयति पाणिनत्रं पवित्रम् सद्यो जातं प्रदद्यामि सद्यो जाताय वै नमो नमः भवे भवेवाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमो करविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतनमनाय नमो मनोन्मनाय नमः अघोरेभ्यो सघोरेभ्यो घोरघोरकलेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपते ब्रह्मणोऽधिपते ब्रह्मा शिवो मे अस्तु सदा शिवो हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये रुद्राय उमापतये पशुपतये नमो नमः सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलं ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः सर्वो वै रुद्रस्तस्मै रुद्राय नमो अस्तु पुरुषो वै रुद्रः सर्वो नमो नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं जयत सर्वो स रुद्रस्तस्मै रुद्राय नमो अस्तु तद्रुद्राय प्रचेतसे वेदश्रमाय तप्यसे भोजे वसन्तमगुं हृदे सर्वोजे स रुद्रस्तस्मै रुद्राय नमो अस्तु।